Please like and subscribe to Nisha's Classics and press the bell icon. श्री गणेशाय नमः। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्यानानाविधा दुष्टा साधुदेवद्रुहखला अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रयूगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्थौष्ठपल्लवो जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणो पाशपानिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्दो पातु गजस्कन्धस्तनो विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे उर्वङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादो गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदपृष्ठतोऽवतु प्राचां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैरत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद्वायव्यां गजकर्णकः कौबेर्यां निदितपायादिशान्यामिषनन्दनः दिव्याव्यादेकदन्तस्तु रात्रो सन्ध्यासु विघ्नहरत् राक्षसासुरवेतालग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च ग्रहान् दारासुतान् सखीं सर्वायुधधरः पौत्रान् मयूरेशो वतास्तदा कपिलोजादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखिद्वेदं यः कण्ठे धारयेत् सुधिः न भयं जायते तस्य यक्षरक्षपिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं भवेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा इति श्रीगणेशपुराणे उत्तरखण्डे 85तमोऽध्याये श्रीगणेशकवचं सम्पूर्णम्।